महाभागवत महापुराण सप्तम स्कंद अथ द्वितीयोध्याय। हिरण्याक्ष का वध होने पर हिरण्यकशिपु अपनी माता और कुटुंबियों को समझाना। संस्कृत में नारदवाच। भ्रातर्येवं विनिहिते हरिणाक्रोडमूर्तिना हिरण्यकशिपु राजन् पर्यतप्य शुचा आह चेदं वृषाघूर्णः संदष्टदशनच्छद कोपोज्ज्वलद्भ्यां चक्षुर्भ्यां निरीक्षन् धूम्रमम्बरं करालदंष्ट्रोग्रदृष्ट्या दुष्प्रेक्ष्य भ्रुकुटीमुखः शूलमुद्यम्य सदसि दानवानिदमब्रवीत् भो भो दानवदैतेया द्विमूर्धन्स्त्रक्षशम्बर शतबाहो हयग्रीव नमुचे पाक इल्वल विप्रचित्ते मम वचः पुलोमन् शकुनादय शृणुतानन्तरं सर्वे क्रियतामाशुमाचरम् सपत्ने घातितः क्षुद्रैर्भ्राता मे दयतः सुहृत् पाष्णिग्राहेण हरिणा समेनाप्युपधावनये तस्य त्यक्तस्वभावस्य गृणेर्मायावनौकसः भजन्तं भजमानस्य बालस्येवास्तिरात्मनः मच्छूलभिन्नग्रीवस्य भूरिणा रुधिरेण वै रुधिरप्रियं तर्पयिष्ये भ्रातरं मे गतव्यथ तस्मिन् कूटे हिते नष्टे कृत्तमूले वनस्पतौ वटपा इव शुष्यन्ति विष्णुप्राणादिवौकसः तावत्यात भुवं यूयं विप्रक्षत्रसमेधितां सूदयध्वं तपोयज्ञस्वाध्याय व्रतदानिनः विष्णुर्द्विजक्रियामूलो यज्ञो धर्ममयः पुमान् ते वर्षि पितृभूतानां धर्मस्य च परायणम् यत्र यत्र द्विजागावो वेदा वर्णाश्रमां क्रिया तं तं जनपदं यात सन्दीपयत वृश्चत इति ते भर्तृनिर्देशमादाय शिरसा धृता तथा प्रजानां कदनं विदधुः कदनप्रिया पुरग्रामव्रजोद्यानक्षेत्रारामश्रमाकरान् खेटखर्वटघोषांश्च तदहु पत्तनानि च केचित् खन्नित्रैर्बिभिदुः सेतुप्राकारगोपुरान् आजीव्यांश्चिच्छिदुर्वृक्षान् केचित् परशुपाणया त्रातहन् शरणान्यन्ये प्रजानां ज्वलितोन्मुखे एवं विप्रकृते लोके दैत्येन्द्रानुचरैर्मुहुः दिवं देवा परित्यज्य भुवि चेरुर्लक्षितः हिरण्यकशिपुर्भ्रातुः सम्परेत्तस्य दुःखितः कृत्वा कटोदकादीनि भ्रातृपुत्रान् सान्त्वयत् शकुनिं शम्बरं दृष्टं भूतसन्तापनं वृकं कालनाभं महानाभं हरिश्मश्रुमथोत्कचं तन्मातरं वृषाभानुं दितिं च जननीं गिरा श्लक्ष्णया देशकालज्ञ इदमाह जनेश्वर। हिरण्यकशिपुरुवाच। आम्बाम्बहे वधूः पुत्रा वीरम् आहर्थ शोचितुं रिपोरभिमुखे श्लाघ्यः शूराणां वद ईप्सित भूतानामिह संवासः प्रपायामिव सुव्रते दैवेनैकत्र स्नीतानामुन्नीतानां स्वकर्मभिः नित्य आत्मा व्ययः शुद्धः स्वर्गः सर्ववित्पर दत्ते सावात्मनो लिङ्गं मायया विसृजन् गुणान् यथाम्भसा प्रचलता तरवोऽपि चलाइव चक्षुषा भ्राम्यमाणेन दृश्यते चलतीव भूः एवं गुणैर्भ्राम्यमाणे मनस्य विकलः पुमान् याति तत्साम्यतां भद्रे ह्यालिङ्गो लिङ्गमानिव एष आत्मविपर्यासो
ह्यालिङ्गे लिङ्गभावना एष प्रिया प्रियैर्योगो वियोगः कर्म संसृति संभवश्च विनाशश्च शोकश्च विविधः स्मृतः अविवेकश्च चिन्ता च विवेका स्मृतिरेव च अत्राप्युदाहरन्तीममितिहासं पुरान्तनं यमस्य प्रेतबन्धूनां संवादं तं निबोधत उशीनरेष्वभूद्राजा सुयज्ञ इति विश्रुतः सपत्ने निहतो युद्धे ज्ञातयस्तमुपासत विशीर्णरत्नकवचं विभ्रष्टाभरणस्रजं शरनिर्भिन्नहृदयं शयानमसृगावलं प्रकीर्णकेशं ध्वस्ताक्षं रभसा दष्टदच्छदं रजः कुण्ठमुखाम्भोजं छिन्नायुधभुजं हृदे उशीनरेन्द्रं विधिना तथा कृतं पतिं महिष्यः प्रसमीक्ष्य दुःखिता हतास्मनाथेति करैरुरोभृंशं नन्त्यो मुहस्तत्प्रदयोरुपापतन् रुदत्य उच्चैर्दयिताङ्घ्रिपङ्कजं सिञ्चन्त्य अस्त्रैः कुचकुङ्कुमारुणैः विस्त्रस्तकेशाभरणा शुचं नृणां सृजन्त्य आक्रन्दनया विलेपिरे अहो विधात्रा करुणेन नः प्रभो भवान् प्रणीतो दृगगोचरां दशाम् उशीनराणमसि वृत्तिदः पुरा कृतोऽधुना येन शुचां विवर्धनः त्वया कृतज्ञेन वयं महीपते कथं विनास्याम सुहृत्तमेन ते तत्रानुयानं तव वीरपादयो शुश्रूषतीनां दिश यत्र यास्यसि एवं विलपतीनां वै परिगृह्यं मृतं पतिम् अनिच्छतीनां निर्हारमर्कोस्तं सन्न्यवर्तत तत्र प्रेतबन्धूनामाश्रित्य परिदेवतम् आहतान् बालको भूत्वा यमः स्वयमुपागतः यमुवाच अहो अमीषां वयसाधिकानां विपश्यतां लोकविधिं विमोहः यत्रागतस्तत्र गतं मनुष्यं स्वयं सधर्मा अपि शोचन्त्य पार्थम् अहो वयं धन्यतमा यदत्र त्यक्ता पितृभ्यां न विचिन्तयामः अभक्ष्यमाणा अबलावृकादिभिः सरक्षिता रक्षति यो हि गर्भे य इच्छयेष सृजतीदमव्ययो य एव रक्षत्यवलुम्पते च यः तस्याबला क्रीडनमाहुरीषितोश्चराचरं निग्रहः सङ्ग्रहे प्रभु पथिच्युतं तिष्ठति दिष्टरक्षितं गृहे स्थितं तद्विहतं विनश्यति जीवत्यनाथोऽपि तदीक्षितो वने गृहेऽपि गुप्तोऽस्य हतो न जीवति भूतानि तेस्ते निजयोनिकर्मभिर्भवन्ति कालेन भवन्ति सर्वशः न तत्र आत्मा प्रकृतावपि स्थितस्तस्या गुणैरन्यतमो निबध्यते इदं शरीरं पुरुषस्य मोहजं यथा पृथक् भौतिकमीयते गृहं यथोदकै पार्थिर्वतैजसैर्जन कालेन जातो विकृतो विनश्यति यथा नलो दारुषु भिन्न ईयते यथा नीलो देहगतः पृथक् स्थितः यथा नभः सर्वगतं न सज्जते तथा पुमान् सर्वगुणाश्रयः परः सुयज्ञनन्वयं शेते मूढा यमुनशोचतः यः श्रोता योऽनुवक्तेह स न दृश्येत कर्हिचित् न श्रोतानानुवक्तायं मुख्योऽप्यत्र महानसौ यस्त्वहेन्द्रियवानात्मा स चान्या प्राणदेहयो भूतेन्द्रियमनोलिङ्गान् देहानुच्चावचान् विभु
भजत्युत्सृजति ह्यान्यस्तच्चापि स्वेन तेजसा यावलिङ्गान्वितो ह्यात्मा तावत् कर्म निबन्धनं ततो विपर्यः क्लेशो मायायोगोऽनुवर्तते वितथाभिनि वेशोऽयं यद्गुणेष्वर्थदृग्वच यथा मनोरथः स्वप्नः सर्वमेन्द्रियकं वृषा अथ नित्यमनित्यं वा नेह शोचन्ति तद्विद नान्यथा शक्यते कर्तुं स्वभावः शोचतामिति लुब्धको विपिने कश्चित् पक्षिणां निर्मितोऽन्तकः वितत्य जालं विदधे तत्र तत्र प्रलोभयन् कुलिङ्गमिथुनं तत्र विचरत् समदृश्यत तयोः कुलुङ्गी सहसा लुब्धकेन प्रलोभिता सा सज्जत शुचस्तन्त्यां महिषी कालयन्त्रिता कुलङ्गिस्तां तथापन्नां निरीक्ष्य भृशुदुःखितः स्नेहादकल्पः कृपणः कृपणां पर्यदेवयत् अहो अकुर्णो देवः श्रिया करुणया विभु कृपणं मानुषोचन्त्या दीनया किं करिष्यति कामं नयतु मां देवः किमर्थेनात्मनो हि मे दीनेन जीवता दुःखं मनेन विधुरायुषा कथं त्वजातपक्षांस्तान् मातृहीनान् बिभर्म्यहं मन्दभाग्याः प्रतीक्षन्ते नीडे मे मातरं प्रजाः एवं कुलिङ्गं विलपन्तमारात् प्रिया वियोगातुरमश्रुकण्ठं स एव तं शाकुनिकः शरेण विव्याधकालप्रहितो विलीनः एवं यूयं पश्यन्त्य आत्मापायमबुद्धयः नैनं प्राप्स्यथ शोचन्त्यः पतिं वर्षशतैरपि हिरण्यकशिपुरुवाच बाल एवं प्रवदति सर्वे विस्मितचेतसः ज्ञातयो मेनिरे सर्वमनित्यमयथोत्थितं यम एतदुपाख्याय तत्रैवान्तरधीयत ज्ञातयोऽपि सुयज्ञस्य चक्रुर्यत्साम्परायिकं ततः शोचतमायूयं परं चात्मानमेव च क आत्मा कः परो वात्र स्वीयः पारक्य एव वा स्वपराभिनिवेशेन विना ज्ञानेन देहिनां नारदवाच इति दैत्यपतेर्वाक्यं तितिराकर्ण्य सस्नुषा पुत्रशोकं क्षणात् त्यक्त्वा तत्त्वे चित्तमधारयत्